श्रीगुरुभ्यो नमः। हरिः ओम्। त्र्यम्बकं यजामहे त्र्यम्बकमिति त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् सुगन्धिमिति सुगन्धिम् पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् अमृतादित्यमृतात् यो रुद्रो अग्नौ यः यो अप्सु यः अप्स्वित्यप्सु य ओषधीषु यः यो रुद्रो विश्वा भुवना विवेश आविवेश तस्मै विवेश तस्मै रुद्राय नमः। नमो अस्त्वित्यस्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ तत्सत्। श्रीकण्ठेश्वरार्पणमस्तु।